स्वस्ति वाचनं पर्याप्तः। अपने अंतर को लेकर के बड़े भाव, बड़े प्रेम के साथ इष्ट देवता, कुल देवता, ग्राम देवता, ओम बांके बिहारी देवता का स्मरण करेंगे। हरि ओम। महागणनाथ सरस्वती शुक्र बृहस्पति पंचेतां स्मरे नित्यं वेदवाणीं प्रवरदये। वक्रतुण्ड महाकाय कोटि सूर्य समप्रभा निर्विघ्नं कुरु मे देवा सर्वकार्येषु सर्वदा। हरि ओम। स्वस्तये स्वस्ति न इन्द्रो बृहस्पतिः, स्वस्तये स्वस्ति नः पूषा विश्ववेदाः, स्वस्तिरन्तरिक्षो अरिष्टनेमिः, स्वस्ति नो बृहस्पतिर्दधातु। बृहत्सवामरुतः पृश्निमातरः सौभान्यामानो बृहते कुचकमय अग्निर्मानवः सूर्यक्षतो प्रसवेनो देवा अवसागमने। भद्रं कर्णेभिः शृणुयाम देवा, भद्रं पश्येमाक्षभिर्यजत्राः।